श्री गुरुभ्यो नमः। श्री रामचंद्र परब्रह्मणे नमः। सर्वेभ्यः इदानीं समवायविषये न्यायसिद्धान्तमुक्तावल्या किमुक्तम् इति किञ्चित् चिन्तयामः। नित्यत्वे सति सम्बन्धत्वम् इति समवायस्य शृङ्खला। अत्र सम्बन्धत्वम् इत्येव वदामः, नित्यत्वं न वदामः चेत् किं भवति? संयोगादिः अतिव्यक्तिः। संयोगसम्बन्धः अस्ति, तत्र सम्बन्धत्वं वर्तते इति कारणम्। अतः नित्यत्वमपि तत्र वक्तव्यम्। यदि केवलं नित्यत्वं समवायस्य लक्षणम् इति वदामः, परमाणुवादिषु आकाशादिषु तत्र अतिव्यक्तिः। अतः नित्यत्वमपि आवश्यकं भवति, सम्बन्धत्वमपि आवश्यकं भवति। नित्यत्वे सति सम्बन्धत्वं समवायस्य लक्षणम्। समवायसम्बन्धः कुत्र भवति इति जिज्ञासायां कारिकायां एवम् उक्तं भवति। घटादीनां कपालादौ द्रव्येषु गुणकर्मणोः तेषु जातेश्च सम्बन्धः समवायप्रकीर्तितः इति उक्तमस्ति। घटादीनां कपालादौ अर्थात् अवयवयोः मध्ये तदा गुणकर्मणोः गुणगुणिनोः क्रियाक्रियावतः तेषु जातेश्च सम्बन्धः जातिद्वयोः मध्ये च शब्देन नित्यद्रव्यविशेषयोश्च समवायसम्बन्धः इति उक्तमस्ति। मीमांसकानां मते विशेषणविशेषयोः मध्ये विवक्षितः सम्बन्धः भवति स्वरूपसम्बन्धः। अतः स्वरूपसम्बन्धः तु अस्माभिः साधितमेव। पुनः नैयायिकेन साध्यते चेत् तत्र सिद्धसाधनदोषः भवति। अतः न च स्वरूपसम्बन्धेन सिद्धसाधनम् अर्थान्तरं वा इति कल्पितः अस्ति। गुणक्रियादिविशिष्टबुद्धिः विशेषणविशेषसम्बन्धविषया विशिष्टबुद्धित्वात् दण्डी पुरुषः इति विशिष्टबुद्धिः इति। तदा नैयायिकः वदति अनन्तस्वरूपसम्बन्धकल्पने गौरवात् लाघवात् एकसमवायसिद्ध्यते। अस्माभिः साधितं समवायसम्बन्धः न तु स्वरूपसम्बन्धः, अतः सिद्धसाधनदोषं नास्ति। नैयायिकः तदा पूर्वपक्षः वदति अर्थान्तरं वा, अर्थात् अस्माभिः यत् साधितं स्वरूपसम्बन्धः तदेव समवाय नाम्ना भवद्भिः अपि साधितम्। अर्थान्तरम् अभीष्टस्य अर्थान्तरम् इत्युक्ते अभीष्टस्य असिद्धिः। अभीष्टः तत्र न सिद्ध्यते, अनभीष्टस्य सिद्ध्यते। अर्थात् समवायं साधयितुं प्रवृत्तः नैयायिकः स्वरूपसम्बन्धमेव साधितवान् अस्ति, किन्तु समवायः इति नाम्ना वदति, अतः अर्थान्तरम्। यदि सुलभरूपेण वक्तव्यं चेत् एकः पङ्क्तिः अस्ति खलु, अस्माभिः सदा उदाहरणरूपेण स्वीक्रियते। सर्वत्र विनायकं प्रकुर्वाणः रचयामास वानरम्। यदा विनायकं प्रकुर्वाणः वानरं रचयामास तदेव समवायं साधयितुं प्रवृत्तः। अत्र स्वरूपमेव साधितवान्, अत्र स्वरूपसम्बन्धः एव सिद्ध्यति इति तेषां मतं। तदा सिद्धान्तवादी वदति, नैयायिकः वदति यदा दण्डी पुरुषः इति विशिष्टबिन्दौ विशेषणविशेष्योर्मध्ये संयोगसम्बन्धः। यदा रक्तः घटः इति वदामः तत्रापि कश्चन सम्बन्धः वक्तव्यः खलु। तत्र संयोगादिसम्बन्धः वर्तते वा रक्तः घटः इत्युक्ते तत्र संयोगादिसम्बन्धः न भवति। कालिकः सम्बन्धः अपि एवमेव भवति। यदा घटरूपयोः सम्बन्धः यदा भवति तदेव ज्ञानात्मनः सम्बन्धः अपि भवितुमर्हति। उभयत्रापि प्रकारकरूपेण गुणः एव भासते, विशेष्यरूपेण क्रिया एव भासते। गुणप्रकारत्व द्रव्यविशेषत्वमेव। कालभिन्नः नित्यः पदार्थः किल आत्मा, तत्र तत्तु अनियोगिविद्या भासते वा? अनियोगिविद्या न प्रतीयते।
अभावीयसम्बन्धात् विलक्षणः स्वरूपसम्बन्धः अभावे वर्तते चेत् अभावीयसम्बन्धात् अत्र विलक्षणः सम्बन्धः अतः न स्वरूपसम्बन्धः वक्तुं शक्यते यतः अभावप्रतियोगिकत्व अभावः यदि परम्परासम्बन्धः वा इत्युक्ते तदपि न भवति वृत्तिनिरान्ति स्वापेक्षया भिन्नमेव प्रतियोगिकविधिः अवगाहते वर्तते अतः तादात्म्यसम्बन्धः न भवति स्वापेक्षया भिन्नः चेत् स्वतादात्म्यसम्बन्धः भवितुं नार्हति अतः युक्तसम्बन्धानाम् अभावः समवायः अतिरिक्तः सम्बन्धः इति निर्णीतः यदि भूतले घटाभावः इत्यत्र स्वयमेव स्वरूपेण सम्बन्धः वर्तते भूतलस्वरूपमपि भवति घटाभावस्वरूपश्च एवमेव यदि गुणक्रियादिविशिष्टेषु यदि स्वरूपसम्बन्धः अनन्तेषु धर्मेषु द्रव्य गुण कर्म जाति विशेष विशेषेषु तस्य सम्बन्धता वक्तव्यं भवति पुनः प्रतियोगित्व अनियोगित्व कथनादिकं भवति एतत् सर्वमपि गौरवं स्यात् खलु तदपेक्षया समवायः एकः अतिरिक्तः धर्मः स्वीकृत्य उच्यते लाघवो भवति तदपि नास्ति स्वरूपसम्बन्धस्तु प्रतियोगिरूपस्वरूपः वा अनियोगिरूपस्वरूपः न तु अतिरिक्तः स्वरूपसम्बन्धः अनन्तः अनित्यः भिन्नः समवायसम्बन्धः यदा अस्माभिः निरूपितः सः एकः नित्यः स्वतन्त्रः अतिरिक्तः च इति दर्शयति तदा पूर्वपक्षः वदति समवायः एकः इति भवद्भिः उक्तं खलु न च समवायस्य एकत्वे वायौ रूपवत्ता बुद्धिप्रसङ्गः यदि समवायस्य एकत्वं चेत् घटे विद्यमानं रूपं समवायः चेत् वायौ विद्यमानः स्पर्शः अपि समवायः एकः एव चेत् वायौ अपि तदैव रूपत्वं सिद्ध्येत् यदा वायौ विद्यमानः स्पर्शः समवायः तदा घटे विद्यमानं रूपः समवायः चेत् द्वयोः समवायः एकः भवति इति भवद्भिः उक्तं वायुस्पर्शत्वेन सह रूपवत्ता बुद्धिः अपि स्यात् खलु इति पूर्वपक्षस्य सिद्धान्तवादीतस्य समाधानरूपेण एवं वदति तत्र रूपसमवायसत्येति रूपाभावात् रूपसमवायसत्येति तत् सम्बन्धिनः रूपस्य अभावः अत्र किञ्चित् एकम् उदाहरणं सुलभरूपेण अवगमनं चिन्तयामः गृहात् एकः छात्रः कस्मिंश्चित् ग्रामे गुरुकुलम् आगतः यद्यपि तत् सम्बन्धः तस्य सम्बन्धः गृहे वर्तते गृहे सः बालकः एव तस्य सम्बन्धः वर्तते किन्तु सः इदानीं कः वर्तते गुरुकुले वर्तमानत्वात् तस्य प्रतीतिः गृहे भवति वा तस्य प्रतीतिः तु गुरुकुले भवति यद्यपि तस्य सम्बन्धः गृहे वर्तते किन्तु तस्य प्रतीतिस्तु कुत्र भवति गुरुकुले एव भवति खलु तदैव रूपसमवायः सम्बन्धः वर्तते न इति न वदामः किन्तु वायुरूपम् अस्ति वा चेत् नास्ति अतः सम्बन्धिनः अभावत्वात् रूपस्य अभावात् तत्र रूपः न प्रतीयते समवायस्य एकत्वस्य कार्येपि न दोषः भवति यतः यद्यपि समवायः एकः अपि समवाये निरूपित अधिकरणाः भिन्नाः भवन्ति रूपप्रतियोगिकसमवाय अधिकरणतः पृथिवी अप्पु तेजसः भवति न वायुः भवति अतः तत्र दोषः किञ्चित् न भवति पूर्वपक्षः न चैवम् अभावस्यापि वैशिष्ट्यं सम्बन्धान्तरं सिद्ध्यति यदा भवता समवायः इति अतिरिक्तः सम्बन्धः साध्यते तदैव अभावस्यापि वैशिष्ट्यमिति सम्बन्धान्तरम् अस्माभिः साध्यते चेत् तदा सिद्धान्तवादी वदति तस्य नित्यत्वे भूतले घटानयनानन्तरमपि घटाभाववृद्धिप्रसङ्गात्
घटाभावस्य तत्र सत्त्वात् तस्य च नित्यत्वात् इति वदति। घटाभावः नित्यः, अभावः नित्यः। घटाभावः अत्यन्ताभावः खलु नित्यः। यदि वैशिष्ट्यसम्बन्धः अपि नित्यः तत्र अभावे क्रिया न भवति इति कारणात् प्रतियोगिनः आगमनेपि घटाभावः तत्रैव वर्तते। उदाहरणार्थं कश्चन पुरुषः चेन्नैतः काशीं गतः इति चिन्तयामः। मैत्रः यागचैत्रः चेन्नैनगरात् काशीं गतः। तत्र गङ्गायां स्नानं कुर्मः, गङ्गायां मृतः एव। तस्यां प्रतीतिः काश्यां न भवति इति सत्यं, किन्तु गृहे भवति वा? चेन्नैनगरे तस्य प्रतीतिः भवति वा? तस्य तत्रापि न भवति खलु। अतः किं वदन्ति ते, उदाहरणार्थं यदा तथैव घटाभावः यदि नष्टः चेत् तस्य प्रतीतिः कुत्रापि न भवति। तत्र किमुक्तं भवति, तत्र तस्य नित्यत्वे भूतले घट आनयनानन्तरमपि घटाभावबुद्धिप्रसङ्गात् घटस्य आनयनानन्तरमपि घटाभावः तत्र न नश्यति। तदेव तस्मिन्नेव अर्थे अन्यथा अर्थात् घटाभावः नित्यः इति न स्वीक्रियते चेत् अनित्यः इति स्वीक्रियते चेत् देशान्तरेपि घटाभावप्रतीतिः नश्यति। यदा चैत्रस्य प्रतीतिः यत्र चेन्नैनगरेपि न भवति, काश्यामपि न भवति, तथैव तत्रापि घटाभावस्य यदि घटाभावः अनित्यः चेत् देशान्तरेपि घटाभावप्रतीतिः न भवति। किन्तु घटाभावस्य कदापि नाशः न भवति। यदि वदामः चेत् सः नित्यः भवति अभावः। सम्बन्धिनः सत्तेपि द्वयोः मध्ये सम्बन्धः नष्टः चेदपि विशिष्टबुद्धिः न भवति इति एकः। यदा उदाहरणं पश्यामः, उत्पीठिका अस्ति, उत्पीठिकायाः पुस्तकम् अस्ति इति चिन्तयामः। उत्पीठिकां पश्यामः चेत् पुस्तकविशिष्ट उत्पीठिका इति वदामः। विशिष्टबुद्ध्या पुस्तकविशिष्ट उत्पीठिका। तत्र स्थातु पुस्तकं निष्कासयामि, पुस्तकम् अन्यत्र निवेशयामि समीपे एव। तत्र पुस्तकं नास्ति वा इति चेत् समीपे एव पुस्तकः भवति। तत्र उत्पीठिका नास्ति वा इति चेत् उत्पीठिकापि तत्रैव। किन्तु तत्र किं नास्ति, द्वयोः सम्बन्धिनः सत्यम् अस्ति। उत्पीठिका अपि अस्ति, पुस्तकमपि अस्ति, तयोर्मध्ये सम्बन्धः अस्ति। अतः न प्रतीयते, विशिष्टबुद्धिः न प्रतीयते। वैशिष्ट्यस्य नित्यत्वे तु अनन्तवैशिष्ट्यकल्पेन तत्र गौरवम् इति नैयायिकाः। पूर्वपक्षः वदति, तर्हि कः सम्बन्धः आवश्यकः इति तेषां सिद्धान्तः। इत्थञ्च तत्तत्कालीनं तत्तद्भूतलादिकं तत्तदभावानां सम्बन्धः इति स्वरूपसम्बन्धः। भूतलस्य नाशः भवति वा इति चेत् न भवति। यदि स्वरूपसम्बन्धः घटाभावः इति वदामः, स तु नित्यः, तस्य अपि नाशः नश्यति। अतः यस्मिन् काले यत्र भूतलादौ घटः नास्ति तत्र घटाभाववत् भूतलम् इति ज्ञानं तत्कालीनं। यत्र भूतलादौ घटः आनीतः तत्र घटवद् भूतलम् इति ज्ञानमपि तत्कालीनं। नैयायिकः पुनः वदति, मम तु घटे पाकरक्तदशायां श्यामरूपस्य नष्टत्वात् न तद्वत्ता बुद्धिः। यद्यपि समवायः नित्यः इति वदामः, प्रथमं घटे श्यामरूपत्वम् आसीत्, पाकानन्तरं रक्तरूपे श्यामरूपत्वम् अस्ति वा नास्ति वा इति चेत् अस्माकं मध्ये वक्तुं शक्यते। पाकदशायां रक्तघटे श्यामरूपस्य नष्टत्वात् न तद्वत्ता बुद्धिः। यदि दोषाः सन्ति चेत् अवश्यं शोचनीयम्। धन्यवादः।